श्री उन्मेश भैया साहब पाटिल जी, इन सब अहम उन्मेश भैया साहेब पाटिल लोकसभायाः सदस्यत्वेन निर्वाचितः निश्चयेन परमेश्वरस्य नाम्ना शपेयतम विधिना स्थापितम भारतस्य संविधानं प्रति सत्यां श्रद्धां निष्ठां च धारिष्ये। यदहं भारतस्य संपूर्णं प्रभुत्व संपन्नता अखंडतां च राक्षिक्षयामि तथा यदमदं गृहीतुमहं मुद्यते अस्मि तस्य कर्तव्यानि श्रद्धापूर्वकं निर्वक्षयामि। नींद भी खत्म हो गई।